नमो नमः। अस्मिन् संसारे किं सर्वेव विद्वांसः सन्ति न कदाचित् भ्रमाः दृश्यन्ते अन्यत्र। मूर्खाः सन्ति ते ज्ञान विज्ञान कुविदाः न सन्ति, यद्यपि सन्ति तथापि प्रयोगे न तु कुशलाः। अतः एवं बहु समीचीनतया कथ्यते यत् मृत्युस्थाने अपि मृत्योः समयः समागतः, मूर्खाः मदनात् एव कामपीडायाः न तु एव मुक्ताः भवन्ति, ते कदाचित् लोभेन एव तत्र रताः भवन्ति। आनन्दस्य मार्गः रुद्धः भवति, पुनश्चैव कामेन आसक्तत्वात् एव जन्ममृत्योः चक्रे जनाः मूर्खाः निपतिताः भूत्वा आगच्छन्ति गच्छन्ति आगच्छन्ति गच्छन्ति, एवं क्रमः एव निरन्तरं चलति एव। किं शैक्षिकम् अस्ति? मनसः निग्रहणं कार्यम् इन्द्रियस्य विषयेभ्यः, तदा एव शान्तिर्भविष्यति। योगेन अभ्यासेन सद्ग्रन्थपठनेन सत्सङ्गतिषु एव सत्सङ्गतिभिः एव सत्सङ्गैः सज्जनैः सङ्गैः एव मैत्रीं कृत्वा तत्र पठित्वा किञ्चित् शिक्षणं कृत्वा एव मनसः निग्रहणं भवति। अनेन एव आनन्दः जायते। अथवा यदि मनसः निग्रहणं न क्रियते तदा मूर्खः यथा पीडां प्राप्नोति तथैव अन्येषां गतिर्भविष्यति इति। नमो नमः। जय जगन्नाथ।